पूजां करोमि विवेकाख्य मङ्गलाय तनोहरि अपवित्रो पवित्रो वा सर्वस्कामसु विवायास्मीति पुण्डरीकाक्षा समाभाय ध्यानधरा शुचि पुण्डरीकाक्षा पुनातु पुण्डरीकाक्षा पुनातु पुण्डरीकाक्षा पुनातु भर्तु प्रसादः। हरिः ओं महाकेशवाय नमः माधवाय नमः नारायणाय नमः प्राथम्याहतो प्रसादं ऋषिकेशाय नमः। ॐ हरि ओं हतो प्रसादाय ॐ केशवाय नमः माधवाय नमः नारायणाय नमः प्राथम्याहतो प्रसादं ऋषिकेशाय नमो नमः। ॐ हरि ओं मा सर्वभूतेभूता भूता भूमिसंस्थिता भूताभिसन्तानारस्तेन अपाकर्माणि भूतानि जाता सर्वं सर्वेषां योगेन पूजार्थं समावे। ॐ प्राते नमः ॐ आवासे नमः ॐ प्रतीते नमः ॐ उदीते नमः ॐ ऊर्ध्वाय नमः श्री पूजा भूमि नमो नमः। पृथिवीमन्त्रस्यां आधारशक्ति नमः कमलासनाय नमः कूर्मासनाय नमः कृष्णाय नमः सर्वभूताक्षापि गन्धपुष्पं समर्पयामि नमस्करोमि। ॐ चौनापृथिवीनो भवन्निरतरा निधि चर्चा सर्वसम्पदाः देवी भगवती सर्वमण्डले विष्णुभक्ति नमस्तुभ्यं पादपद्मपुरातवे दीपदीपाय नमः दीपज्योति परमज्योति दीपज्योतिरागं दीपोहरतु पापं पूजादीपं नमस्ते शिवं करोति कल्याणम् आरोग्यं सुसम्पदा सर्वकष्टविनाशाय दीपज्योति नमस्ते दीपदीपाय नमः भैरवाय देवदेवाय नमो नमः। ॐ सर्वदाशास्त्री गन्धपुष्पं समर्पयामि नमस्करोमि। ॐ देवराज सेव्यमान पावनाग्नि पङ्कजं व्यालयसूत्रबिन्दुशेखरं कृपाकरं नारदादियोगवृन्दवन्दितं दिगम्बरं काशिकापुरादिनाथकालभैरवं भजे कालभैरवं भजे दीपदीपाय मधुभैरवेदाय नमः। मन्त्रपुष्पाञ्जलि समर्पयामि। श्रीगन्धपत्न्या बहुरात्रे सर्वलोकेतमहिमानां हरि ओं मङ्गलं भगवान् विष्णु मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्ष मङ्गलाय तनोहरि। ॐ हरि ओं मारो वजः कृतमो जन्तु विशतो ददातु अपरितासा उद्विदः देवानुदक तदमिदमृदियसन्नपायो रक्षितारो दिवे दिवे देवानां भद्रात्मजे नियतां देवानां आदिरविनो निर्वर्ततां देवानां खड्गमुपदे वयं देव आयुः प्रतिरन्तु कीर्तितां पूर्वयानि विद भूमहे वयं भगं मित्रमदितिन दक्षिणमदृढं अर्यमणं वरुणं वंशो मम सरस्वतीनः सुभगामयजरदा तन्नो वातु मयो विवातु वेगजन्तं माता पृथिवी तरुदाधो तद्रावणाः धूमसुतो मयो भुवत्सुना शृणुतं दिशारुवं तमीशाना जगत्सर्तत् उपस्पतिं धियं दिनमवधेनुमयि ऊहानौ यथा वेदसां सदृशे रचितापायु सदासुतै स्वधिनयन्दो दशर्वाः स्वस्तिनः पूषा विश्ववेदाः स्वस्तिनसारिषु अरिष्टनेमिः स्वस्तिनो बृहस्पतिर्ददातु विकरत्वामरुतः पुष्टिमादरः शुभं जावानुविदधे कुजमयः अग्निदिवा मनवः सूर्यचक्षसो विश्वेनो देवावसागमन्यः भद्रं कर्णेभिः शृणुयाम देवा भद्रं वसेम शविजयत्रायतिरङ्गे सुषुव वंशतनो भृव्यते मयि देवहितं ददायु तदमिन्नु शरदो वन्ति देवा जगानचन्द्र जरसन्तनु नामः पुत्रासु जगपितरो भवन्ति मानो मर्यारीरिखता युगन्तो मत्सुजो नदिरन्तरिक्ष मदिर्माता स पिता स पुत्राः विश्वे देवाः अदितिः पञ्च। ॐ द्यौः शान्ति अन्तरिक्षं शान्ति पृथिवी शान्ति आपा शान्तिरोखरयः शान्ति वनस्पतयः शान्ति विश्वे देवाः शान्ति ब्रह्मा शान्ति शान्तिरेव शान्ति सामा शान्तिरेधि सुशान्तिर्भवतु सर्वाणि सुशान्तिर्भवतु। हरे ओम्। ॐ श्री ब्रह्माधिपतयेभ्यो नमः, लक्ष्मीनारायणाय नमः, महापतिमहेश्वराय नमः, वाणीहिरण्यगर्भाय नमः, शशिपुरन्द्राय नमः, मातापिता चरणकमलेभ्यो नमः, इष्टदेवताभ्यो नमः, कुलदेवताभ्यो नमः, ग्रामदेवताभ्यो नमः, स्थानदेवताभ्यो नमः, वासुदेवताभ्यो नमः, पुत्रदेवताभ्यो नमः, सर्वे देवेभ्यो नमः, सर्वे ब्राह्मणेभ्यो नमः, सर्वेभ्यो तीर्थेभ्यो नमः, सर्वेभ्यो ऋषिभ्यो नमः। ॐ श्रीमन्महागणाधिपतये नमः। मुखस्य वीरदत्तस्य कपिलो गजकर्णकालम्बोदरस्य विष्णु विघ्ननाशो विनायक धूम्रकेतु गणाध्यक्षो भारचन्द्रो गजानन द्वारसहितानामानि यः पठे शृणुयादति विद्यारम्भे विवाहे च परमेष्ठे तदा सङ्ग्रामे सङ्कटे चैव विघ्नतस्य न जायते। शुक्लाम्बरधर देव सतीवर्णं चतुर्भुजं प्रसन्नं वदनं ध्याये सर्वविघ्नोपशान्तये अभिसिद्ध्यसिद्धि पूजितो या सुरेन्द्रे सर्वविघ्न तस्मै गणाधिपतये नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमस्ते। सर्वदा सर्वकार्येषु नास्ति मङ्गलम् येषां हृदयेषु भगवान् मङ्गलायतनं हरि तदैव लग्नं सुखिनं तदेव ताराबलं तद् बलं तदेव विद्याबलं तदेव बलं तदेव लक्ष्मीपतिधृष्वामी तातेषां दयादेशं विवेकेषां पराजयेषां श्यामोजस्सु गुणासनाय योगेश्वरा विष्णु यत्र पार्थो धनुर्धरा तत्र श्री विजयो भूति ध्रुवानेति मतिर्ममन्या स्वायन्तोपायोजना पारिवासते केशानि च लोकानां योगक्षेमं मया विश्वते सकलसञ्जानं भादनं यत्र जायते पुरुषं तं तं नित्यं प्रदामि शरणं हरि सर्वेषां कालेषु त्रेता भुवनेश्वरा देवादिदन्तनं सिद्धे ब्रह्मोदाननादनं विनायकं ब्रह्माणं ब्रह्मा विष्णुमहेश्वरं कृति प्राण्यादो सर्वकामार्थितये विश्वेशं माधवं दुण्डीदण्डपाणि च भैरवं वन्दे काशीवासुधा भवानी मणिकर्णिकां वक्रतुण्डमहाकाया सूर्यकोटिसमप्रभा निमुकुन्दे देवा सर्वकार्येषु सर्वदा। ॐ हरिः ओम्। ॐ हरे ओम्। तद्वायामि ब्रह्मणा ब्रह्मानस्तापि यजमानो अग्निभिः वरुणे भूतरोषकं समानाय कर्मोगी गन्धद्वारा दुराधर्तादितपुष्टिकरिष्णुं भूतानां कार्योपैषं कालात् कालात् कुर्वन्ति मरुखा परस्परेण ध्रुवेण पद्येन सहस्रेण सतेन च। ॐ हरे ओम्। कृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मृतं च हृणेन सविता रथेन देवो जाति भुवनानि पश्यनाये सूर्या सहस्रासु तेजोराशि जगत्पतय महाभद्रा गिरिवर्गा दिवाकरा सूर्यदेवाय नमः खगाय नमः भास्कराय नमः आदित्याय नमः दिवाकराय नमः गिरिसूर्याय नमो नमः। हरिगं समर्पयामि। ॐ हरे ओं। सर्वभूताशान्ति गन्धक्षतपुष्पं समर्पयामि। ॐ हरे ओं। नमस्करोमि। ॐ हरे ओं। ॐ आदित्य नमस्कारं प्रसीदं भास्करं दिवाकर नमस्ते प्रभानमस्ते। ॐ हरि ओं आदित्याय विद्महे दिवाकराय धीमहि तन्नो सूर्यो प्रचोदयात्। ॐ हरि ओं। विष्णवे नमः विष्णवे नमः विष्णवे नमो नमः। ॐ हरि ओं विष्णु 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 श्रीमद्भगवतो विष्णुराय प्रवर्तमानस्याध्यात्रिब्राह्मणं द्वितीयपरारब्धे श्रीद्वैतवाराकल्पे वैवस्वतमन्वन्तरे अस्मिन् कलियुगे कलिप्रथमतमे भारतखण्डे भूलोके जम्बूद्वीपे आर्यवतान्तर्गते ब्रह्मवते क्षेत्रे क्षेत्रे रघुधाम रूपमाला मंदिर नामक स्थाने त्रयोदशी तिथोऽयं श्री विसर्गोत्पन्ना श्रीमान श्री संजय भूतोऽहं। सपत्नीकोऽहं सपुत्रस्य सपरिवारस्य आयुरारोग्यार्थं श्रीमातं मनोकामना सिद्धार्थं समस्तसुखसमनार्थं श्रुति स्मृति पुराण धर्मर्थकामोक्षप्रसादे अपराध लक्ष्मी प्राप्तां प्राप्त लक्ष्मी चिरायु सततारोग्यार्थं रुद्राभिषेकं करिष्ये। ॐ गजागतु दूरमुदयति देवं संस्कृतस्य तथैवेति दूरगमं ज्योतिकां ज्योतिकां तन्मे मनः शिवसङ्कल्पमस्तु। हरि ओं श्री वरुणदेवाय नमः। ॐ कलशसेमुखे विष्णुकण्ठे रुद्रसमाधिता मूले तस्य मध्ये मध्ये मात्र गणायितांशोसारा सप्ते सद्वीपे वसुन्धरा ऋग्वेदो सामवेदो सहिता सन्तु कलशन्तु समाधिता वरुणदेवाय नमो नमः। ॐ हरे ओं एकावानस्य महिमातो जायस्य लोकाः पादो वसुन्दो भूतान् पादस्य नितन्दुरे पादं पादो आत्मं जलं समर्पयामि पया पृथिव्यां वयो ओगधेषु वयो दिगन्तरिक्षवयो दा पयसति प्रदिशा पञ्चम्यां पञ्चनद्याः दर्पदि मतियन्ति सहस्रोषता पञ्चदाशो देषु भवत्सविता। ॐ सत्पायामि ब्रह्मणा ब्रह्मानस्ता शास्त्री यजमानं हरिभिः यजमानो वरुणेन भोजभूषुकं समानायो ब्रह्मोभिः ॐ यज्ञोपवीतं परमं पवित्रं प्रजापतिः एकं सुखादायुष्यमग्नं सत्यं यज्ञोपवीतं परमसुशील बन्धुकारानुराधता विष्णुपुष्टिकृष्णं जलभूतानां दानोदशं गर्भं समर्पयामि चन्द्रमे गन्धाय धूपता अस्तुकथा भवा नमो नमिष्टया मतियोजानुकृते गन्धस्य पुष्पं भूषति पशुमोदकं पुष्पवती पशुपरे अश्वायुषाजुत्वा वीरोधोपाविष्टवा कालात् कालात् प्रवहन्ति पर्पा परस्परे एतेन हैत्रयुद्धेन्द्राद्रुवाकुलं समर्पयामि तस्य धूपं दर्शयामि दीपं दर्शयामि। ॐ हसो प्रधानः ॐ हरे ॐ नाभ्यासीदन्तरिक्षगुणशिष्णु यो सम्मददा प्रजा मोदा सुमदान्धा एकां प्राणाय स्वापानाय दानाय स्वाहोम्याः फलनीया अपना अपूपाया पुमणि बृहस्पति अच्युतानन्दो मुञ्चतो मन्वचार्यफलं समर्पयामि मुदे दीपानुदाउदाभूषणं अशोकसारं संसारं आत्मनिन्दनं समर्पयामि। नमस्करोमि। ॐ नमो नमस्ते स्फटिकप्रभाय सुखेधाराय सुमङ्गलाय सुभाषाय जकासनाय जलाधिनाथाय नमो नमस्ते। पादुपाणि नमस्तुभ्यं परमे देवनायकं यावत् पूजा करिष्यामि यावत् मङ्गलं भगवान् विष्णु मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्ष मङ्गलाय तनोहरि श्रीगणेशाय नमो नमः। ॐ हरे ॐ गजाननं भूतगणाधिसेवितं कपेदुगङ्गोफलचारुवक्षणं उमासुतं सुविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजं नमामि अम्बिकेपादके भगवती महापार्वती नमस्कन्दाय नमः। नन्दीश्वराय नमः। श्रीवासुकिनागाय नमो नमः। सौराश्रीसोमनाथं श्रीशैले मल्लिकार्जुनं उज्जयनं महाकाले ओंकारेश्वरं परालं वैद्यनाथं च डाकिनं भीमशङ्करं सेतुबन्धे पुराणेशं नागेशं नागभावने वाराणस्यापि विश्वेशं त्र्यम्बकं गौतमीतटे हिमालये तु केदारे बुद्धे साध्यवाले एतानि द्वादशलिङ्गानि प्रातः पठेत् सप्तजन्मकृतं पापं भस्मन्नेति विनश्यति ज्योतिशङ्कराय नमो नमः। हरि ओम् ओम हरे ओम ओम गंगे ओम हरे ओम गंगे यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धुकाली कृष्णा प्रतिगण्डतां गणपतये नमः। भगवती पार्वती नमः स्कन्दाय नमः। नन्दीश्वराय नमः। गौरीशङ्कराय नमो नमः। ॐ जलस्नानं समर्पयामि। ॐ पया पृथिव्यां वयो ओषधीषु वयो दिगन्तरिक्षवयो सरस्वती प्रदिशा सन्तु म्यां महा। ॐ हरि ओं श्री परिवाराय नमः। गौरीशङ्कराय नमो नमः। स्नानं समर्पयामि। स्नानमन्ते शुद्धोदकस्नानं सुरबाला अश्विना सहिता श्री रुद्राय रघुपतये कन्यामावलिता भवानी शङ्कराय नमो नमः। स्नानं समर्पयामि। जय स्नानं शुद्धोदविधमिष्टानं शुद्धबालासनं शुद्धबाला महिपालस्वस्तुना श्वेताक्षीरुणस्ते रुद्राय पशुपतये कर्णयामावलिता रुद्रो नमो रूपापादन्या घृतिस्नानमो घृतं विपिच्छे घृतमस्य ज्योतिर्घृते ऋतो घृतमस्य धामानुष्वाधमामानयस्वाधवावक्ष्यभ्यम्मः विपिरवाराय नमः गौरीशङ्कराय नमः भवानीशङ्कराय नमो नमः। घृतिस्नानं समर्पयामि। घृतिस्नानं शुद्धोदविधमिष्टानं शुद्धबालासनं शुद्धबाला महिपालस्वस्तुना यथा श्वेताक्षीरुणस्ते रुद्राय पशुपतये कन्यामावलिता रौद्रो नमो रूपापादन्यावो मधुवादारिताय श्रीकंसन्ति इन्दवामाधुरीना सन्तोगति मधुमन्त्रमधुध्योपादिवा मधु पंचविकाः ओम हरि ओम श्री गौरीशङ्कराय नमः भवानीशङ्कराय नमो नमः आदिसूताय नमः। ओम हरि ओम मधुस्नानं समर्पयामि। मधुस्नानं शुद्धोदविधमिष्टानं शुद्धबाला शुद्धबाला महिपालस्वस्तुना श्वेता श्वेताक्षी गुणश्रीरुद्राय पशुपतये कन्यामावलिता नमो रूपापादन्य मधुस्नानं श्री सत्करिस्नानं ओम हरि ओम नमः भवाय तमयो भवाय नमः शङ्कराय च महेश्वराय च नमः शिवाय च शिवधराय च नमो नमः। गौरीशङ्कराय नमः भवानीशङ्कराय नमो नमः। कृष्णानं सत्करिस्नानं समर्पयामि। ओम गंगे यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी स्नानं प्रतिकरणगामः। ओम हरे ओम पञ्चनद्याः सरस्वतीमपि शत्रु शतामञ्जुला क्रोधेतु भवत् परितः। ओम श्री परिवाराय नमः गौरीशङ्कराय नमो नमः। ओम पञ्चामृतस्नानं समर्पयामि। पञ्चामृतस्नानं शुद्धोदविधमिष्टानं शुद्धबाला शुद्धबाला मणिबालस्वस्तुना श्वेता श्वेताक्षी रुणस्ते रुद्राय पशुपतये कल्यामावलिता रौद्रो नमो रूपापादन्या ओम समुद्रस्वामतनुस्वा इन्द्रस्वा बृहस्पतिगमो फलेषु मो राजा विद्वाने अक्षमासमुद्रते। जय जय श्री सुपरिवाराय नमः गौरीशङ्कराय नमो नमः भवानीशङ्कराय नमो नमः। गन्धोदविस्नानं समर्पयामि। गन्धोदविस्नानं शुद्धोदविधमिष्टानं शुद्धबाला सर्वशुद्धबाला महिपालस्वस्तुना श्वेता श्वेताक्षी रुणस्ते रुद्राय पशुपतये कन्याम अवलिता रौद्रो नमो रूपापादन्यः गन्धोदविस्नानं सर्वे द्रव्यस्नानं समर्पयामि। हरि ओम ओम त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव मृत्युमुक्षीयमामृतात् सर्वे द्रव्यस्नानं समर्पयामि। सुगन्धि द्रव्यस्नानं शुद्धोदविधमिष्टानं शुद्धबाला सर्वशुद्धबाला महिपालस्वस्तुना श्वेता श्वेताक्षी रुणस्ते रुद्राय पशुपतये कन्यामावलिता रौद्रो नमो रूपापादन्यः। ओम हरे ओम मनोज्योतिर्युगदामादत्याभ्यर्गतिजगमिमं करोपरिष्टं जगमिमं शमिमं ददातु विश्वे देवाचार्यमादय कामो प्रतिष्ठा। ओम हृदयाय नमः। ओम अमोदग्नि समिधाजनानं वसिदेवो यदि मुखादन्यो वा योगवया पुर्यामाप्रवानवातिस्ते नासमस्या। ओम धृति स्वाहा। ओम मोदनं दिवो हरितं पृथिव्या वैश्वनरपिता आदातमस्मि हरिवंशं राजमधिकं जनानां मासानं वासं जनयन्ति देवा। ओम शिखाय वंशका ओम मर्माणि देवर्मणा साधयामि सोमस्वाराधा गतिर्नोस्व उर्वरयोगंस्ते प्रणेतु जयन्तं द्वारदेवा मदन्तु। पंचाय ओम महा ओम हरे ओम महा। स्वादर्शितक्षुरोदविशतो मुखो विशतो बाहु भूता विशतश्वासा सम्बाहु जङ्गमन्तिकम् तत्रैवा भूमिजमयन्ति देवैकाओ नेत्राय औषधाओ मानस्तो केतनै मानवायुकिमानो भूमानो अस्वेदुरेकामानो निरानुप्रभामिनोपदे अभिकामं दशतमितवा हवामहे ओमस्राय पङ्गात् ॐ हरे ॐ ध्याये नित्यं वै तं ललितगिरिनिभं चन्द्रावतंसं रत्नाकरपूजरां प्रथमयुवराभीतिरत्नं प्रसन्नं पदमादीं समन्तादिशुभमरगणे व्यागतितं वदनं विशालं विश्ववर्णं विग्रह पञ्चवक्त्रं नेत्रं श्रीगौरीशङ्कराय नमो नमः। भवानी शङ्कराय नमो नमः। हरे नमः। ॐ हरे ॐ श्री गणेशाय नमः। ॐ हरे ॐ गणानां वा गणपतिं गवामहे प्रियाणां वा प्रियपतिं गवामहे निधीनां वा निधिपतिं गवामहे वसु मम आमजानि गर्भधम्मा संजाते गर्भधम्माकाय विष्णु जगच्चनुष्टु पञ्चसा वृष्णवासकु सूरीभिः संयन्तु स्वाद्विपदादादा चतुष्पदात्रिपदादादा गणपदाः विचन्दादादा चतुष्पाः सूरीभिः संयन्तु स्वासकुमाः जगन्मदावृताः सप्रमाविकयाः सतुदेव्याः पूर्वे कामन्धामं दिशा धीरा अनवालेभिः रचोरस्मिन् जजातुमुदयति दूरं अमन्योतिकां ज्योतिरेकां तन्मे मनः शिवसङ्कल्पमस्तु येन क्रमण्यवतो मणिकिमौदगे किणवन्ति विदधेषु धीराः पूर्वं जगत् मन्दाः तन्मे मनः शिवसङ्कल्पमस्तु यत्र ज्ञानमुपदेशो ज्योतिरन्तरमिदं प्रजातु यस्मिन्नरते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भविष्यता परिगृह्यतामन्तेन सर्वं देवेन शोकेन पुरुषा तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् हितासां यस्मिन् प्रतिष्ठितारतानां भाविवाराः तस्मिन् सर्वभूतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु रतिरसवानिवयनमनुख्यामनीयते अविसुविरवादिना इव हतप्रतिकं जलधिरं सविष्टं तन्मे मनः शिवसङ्कल्पमस्तु दीर्घामुखाः दैत्राक्षाः दैत्रपादः सभूमिमं सर्वदत् स्वाददिशरसाकुलं मा मृगाय वेदमं सर्वं जलभूमं जज्जाभागं मा मुखावदं जलन्नेनातिरोहति एतावानस्य महिमादो जायास्य पूर्वाः आलोक्ष्याविषभूतानि कृपादस्यमिदं दिवीकृपादुर्गाउदयदुर्गाः पादु श्रिया भवत्पुनः ततो विकं यत्रामपि दासनान्तरम् विराजजायत विराजुम्बति पूर्वाः ददातु अचरितता पश्चादभूमिमतो पुराः तस्मात् गजागाजभूताः समिदं प्रजलादं मा बभूतां चक्रे वायव्यनारण्यग्राणिजते तस्मात् जाता भूताः सामान्यनगरी गङ्गा भूगिरे तस्मात् सुमादजायता तस्मादगवाजायन्ते यारतः गावो यदि तस्मात् तस्माजाता अजावया तनुजज्ञं ग्रहते पुरुषं पुरुषं जातमग्रतातेन देवाय दन्तताचारिभयते जगरूपं जगरूपरितारकन्नं मुखं किम्माजातेति किम्बाहुः किमरूपायौषिः कामनोऽजमुखमादीतबाहुराजन्यपिताहुः दशाय दशाः परजामुन्दो वजायता चन्द्रमा मुन्दुजातु दूतो वजायता प्राणसंसादन्यरजायता नाभ्यादीतं परिक्षमं जगोदं मधुरा मधुरां मुक्ता श्रोता लोकामकल्पनं जगदुःखेनाधिका देवा यज्ञमतं प्रतावसन्तु जातिराजं कृष्मेदं शरद्वरे दत्ता जातं परिधत्ते सप्तसंविदाः कृताः दीपावलिं तस्मानावतनं पूर्वं रसं जगेन जगमयगन्तके विषाणि धर्माणि प्रथमान्यासं कीर्णासं महिमानः पूर्वेशाजाः सन्ति देवाः अजासमुदापृथिवी रसद्रविषधर्मणः संवत् सागरे दशदष्टाविलधनुमेति धर्मतस्वदेवतामाचारमग्रे धीरामेनं रूपं महन्तमारुज। परिपश्यन्ति वेदा तस्मिन्नादस्य भुवनानि विश्वाहायो देवेभ्यो आत्मतियो देवानां पुरोहिता पूर्वो यो देवेभ्यो जातो नमो रोचाय ब्राह्मैरुक्तं समजन्तो देवाग्रीन्द्रब्रुवाणश्च प्रपदे मन्नो दर्यो प्रपदे साम सामं प्रपदे तज्जो श्रोत्रं प्रपदे वागोजा सौजो मयि प्राणपानो जन्मे चित्रं चक्षुषो हृदयस्य मनसो वातेजनं बृहस्पतितं ददातु सन्तो भवतो भुवनस्य यस्पतिः पूर्वस्वात्सर्गुरेण भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् नसिद्धाभूतिददामृका तथातया सतिष्ठया अस्वादशो मदानामागङ्गिष्टो मदसन्ददाविडा सीतावदैवतु अभिगुणासकेन अमृता जगतिर्नानां सन्तं भवतु मे मया त्वन्ना उच्चारसन्ते विशनाकया विशोदृभ्यावर इन्द्रो विश्वजिराजति संनो अर्बुदेवते संगतन्वदे संनो विन्द्रतो वरुणा समनो वरजनमः संनो इन्द्रो बृहस्पति संनो विष्णुसुमा संनो वातापवतापं अल्पतुर्गतम् अनेकदेवः प्रजन्यो परिवर्ततु आम्निकं भवन्तु नादागं काशीवद्धीयतां संनः इन्द्राणि भवतामभूवि संन इन्द्रवरुणाराजहव्या संन इन्द्रपूगणा वाससूतमिन्द्रा सोमासुरताय संयो संयो देवीरविष्टया आपो भवन्तु पीतये संयोरर्जन्तना सोना पृथिवीको भवत् निरचना निवेदने जच्चानाधर्म समुदाहातो इष्टामयो भुवत्पानुकूर्देकदा तनामयि गणाय दक्षते यो वा दुर्गमो रजस्या भार्यते हनाउदीर्वा मातरा तस्मं नरन्दाम नुवायत्यागयादिनवता आभूजगदता जानां शान्तिरन्तरिक्षं शान्तिः पृथिवी शान्तिरापाः शान्तिरोकलयः शान्तिवनस्पतयः शान्तिर्विश्वे देवाः शान्तिब्रह्मा शान्तिधर्मं शान्ति शान्तिरेव शान्तिः सामा शान्तिरेधे देवं मालोकस्य मातृका सर्वाणि भूतानि समीक्षामि मित्रस्य दक्षिणा सर्वाणि भूतानि समीक्षामि तस्य दक्षिणा समीक्षामि देवं लोके सन्दृशिजातं लोके सन्दृशिजातं नमस्ते हरते नृत्ये अस्य नमस्ता एकलापावो असमभ्यावंशिवो नमस्ते अभिवृद्धि नमस्ते समेते नमस्ते भगवन्नस्तुजागमे हते जगोदरा हमे हमे ततो अभयं कुरु सन्ना कुरु प्रजाभ्यो भयं नापसुभ्या मित्रणापो सन्तु मित्रया तस्मै सन्तु अस्माकं वैश्यन्ता वयं दुःखाकक्षितुरिध्वमृता विक्रमजरतं परेशधरसन्ततं देवी सरदारदां शृणुयाम सरदारदं सर्वां सरदारतमयीना श्यामादरं ततं भूयेत् सरदारदा ॐ हरे ॐ स्वस्ति न इन्द्रो विदधर्वाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नः अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु पया पृथिव्यां पयोगधीर्षुमयो दिगन्तरिके अयोनः पयस्वदेवदिता तन्मुख्यां विष्णुराजपति विष्णु समुद्रेषु विष्णु सूरज विष्णु भूमसि वैष्णवो मसि विष्णवे त्वाम् अग्निदेवता मातो देवता सूर्यो देवता चन्द्रमा देवता वसवो देवता रुद्रा देवता आदित्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिष्ठो देवता वरुणो देवता। ॐ सद्यो जातं प्रवदामि सद्यो जाताय वै नमो नमः भवे भवे नाति भवे भवस्य मां भवोद्भवाय नमः मां देवाय नमः ज्येष्ठाय नमः श्रेष्ठाय नमः रुद्राय नमः कालाय नमः करुणाय नमः करुणाय नमः बलाय नमः सर्वप्रथमाय नमः सर्वभूतप्रणाय नमो ब्रह्माय नमः भूरिभ्यो भूर्भुवः सर्वेभ्यो सर्वेभ्यो नमस्ते। असुरुभ्यो तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ईशानं सर्वविद्यानामीश्वरः सर्व भूतानां ब्रह्मा अधिपतिर् ब्रह्मणो अधिपतिर् ब्रह्मशिवो मे अस्तु सदाशिवोऽहं ॐ शिवो नामधे त्वदेतिस्ते पिता नमस्ते अस्तु मामाये स्वस्ति नमस्ते आम्यायाचार्य रुद्राय भूताय विद्याय वीर्याय ॐ विश्वानदेवाय सर्वकृताय पराशुभाय भद्रं तन्नारुवा ॐ देवशान्तिरन्तरिक्षं शान्ति पृथिवी शान्ति रामाः शान्तिरूपः शान्तिः अनया शान्ति विश्वे देवाः शान्ति ब्रह्मा शान्ति सर्वं शान्ति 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 सामा शान्ति। ॐ सर्वेषां वा एका देवानां गतो यस्तावा सर्वेषामेकं वेदानां कृते विद्यते शान्ति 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 भवतु सर्वाय शान्ति भवतु मे प्रक्षेत्रमणाकृतेन श्री भवानी शंकर महारूपेतारं सदाशिवर्पणमस्तु नमः पार्वतीपतये हर हर महादेव। ओम हरि ओम सुबाला सुबाला मणिपादस्वस्तना श्वेता श्वेताक्षी रूपस्ते रूपाय पशुपतये कन्यामारुता नमो नमो रूपापा धन्यः। ओम हरि ओम श्री परिवाराय नमः। गौरी शंकराय नमः। भवानी शंकराय नमः। पुरुषाय नमः। नीलकंठाय नमः। पार्वतीपतये नमो नमः। ओम सुबाला सुबाला बाला सरस्वती मणिबालस्वस्तना श्वेता श्वेताक्षी रूपाय पशुपतये कन्यामारुताय नमो नमो रूपाय परिवाराय नमः। गौरीशंकराय नमो नमः। सुजीवनिष्ठानं समर्पयामि। ओम हरे ओम आयुवा सुवासा परिविप्राविता सवित्रेण भवति जयमाना देवाता कवयः नियन्त्रिता ओम हंसादेवी ओम हरे ओमः। ओम युवा सुवासु परिवीतागता सवित्रेण भवति जयमाना धीराता कवयः नियन्त्रिता मनसा देवी ओम देवेशाय नमः। स्कन्दाय नमः। नेत्राय नमो नमः। वासुदेवाय नमो नमः। ओम हरि ओमः। वस्त्रं समर्पयामि। वस्त्रां देवी परिकन्दनं ललितं सुधामदीर्घयं आयुष्यमन्नं प्रतिकुं सुरमेतुपवीतं परमसुतेजा। ॐ गन्धवानाधराधर्तामितपुष्टिकविष्णुं भूतानां जय श्रीपरिवाराय नमो नमः। ओम हरि ओमः। गन्धर्वस्वा अखलस्वामिन्द्रस्वा बृहस्पतिपुरो राजानुसार यजमातुपृच्छते। ओम हरे ओम श्री गणपतये नमः। भगवती माता नन्दीश्वराय नमः। ब्रह्मं समर्पयामि। ब्रह्मांशे नीलन्दाय वा प्रिया धूगता अस्तुगता समानो विद्यायोगानुमूर्तिहरे रक्षं समर्पयामि। अच्युतां देवोगदे पञ्चमोदे अतुपर्यस्वाय सामित्वा वीरोपानिष्टवान् लक्ष्मीपुत्रं समर्पयामि। प्राणात्यागं ओहं परमापरस्तरे सुरेण परिवाराय नमो नमः। दुर्वासं समर्पयामि। भगवान् गुरां दे तस्य धूपं दर्शयामि दीपं दर्शयामि। ओम अग्निप्रसादः नैवेद्यं ओम हरि ओमः। ओम नाजासीरन्तरिक्षं शीर्षो सम्मतदा प्रजा गन्धधूपं समर्पयामि। निरसनांशे मध्ये पाणिनाशाभूषणं हस्तप्रधानं मुखप्रधानं आत्मनन्दनं समर्पयामि। ॐ हरि ओं त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् वारुणे बन्धनान् अमामृतात्मं गौरीशङ्कराय भवानीशङ्कराय नमः। सुगन्धिद्रव्यं समर्पयामि। सुगन्धिद्रव्यामि ॐ वस्त्रं वा सुवासोपरि स्वागतः पौत्रेण भवति दयमाना सन्धेरासातवया पादो मनसा देवदन्तः। ॐ हरे ॐ मायुवा सुवासा परिवीतागत पौत्रेण भवति जयमाना सन्धेरासातवया पादो मनसा देवदन्तः। यज्ञोपवीतं परमं पवित्रं प्रजापतिसहितं प्रसादायुष्यमग्नं पतिपुत्रं यज्ञोपवीतं परमस्तुतिरां हरि ओं नमामि समेतान निर्वाणरूपं नमामि समीशान निर्वाणरूपं व्यापकं ब्रह्म वेदस्वरूपं निजं निर्गुणं निर्विकल्पं निरेहं निराकाशमाकाश वासं भजेऽहं निराकारमोङ्कार मूलं तुरीयं राजानुकूलेशमीशं गिरीशं करालमहाकाल कालं कृपालं संसार पारं नतोऽहं तुषारादृशं कास गौरं गमेरं मनोमूर्तिकोटि प्रवासि शरीरं ईश्वरमौलिकलो चारु गंगा लसद्बालबाले कंठे भुजंगा शरत्कुण्डलाम्भो सुनेत्रं विशालं प्रसन्नाननं नीलकण्ठं दयालं मृगादेशचर्मां वरं मुण्डमालं शङ्करं सर्वनाथं भजामि। प्रचण्डं प्रकष्टं प्रबलं परेशं अखण्डं मजं भानु कोटिप्रकाशं प्रियाशूलनिर्मूलनं शूलपाणिं भजेऽहं भवानी पते भावगम्यं कलातीतकल्याण कलपन्तकारी सदा सच्चिदानन्द दाता पुरारी चिदानन्द सन्दोह मोहापहारी प्रसीद प्रसीद प्रभो मन्मथारी नयावतु मानस पादारविन्दं भजन्ति लोके परे वानराणां न तावत् सुखं शान्ति सन्तापनाशं प्रसीद प्रसीद भूतादिवासं न जानामि योगं जपं नैव पूजां न सोऽहं सदा सर्वकाशम्भुतुभ्यं जराजन्मदोषोपपातप्रमाणं प्रभुपाय्यापान मामीश शम्भो। रुद्राष्टकमिदं प्रोक्तं विप्रेण हर्षोदये ये पठन्ति नरा भक्त्या तेषां शम्भु प्रसीदति। करचरणकृतं वा कृतं कर्मजं वा सर्वण्येन मानसं वापराधम् एतममिदं जय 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 करुणादेव श्री महादेव शम्भो। जय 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 करुणादेव श्री महादेव शम्भो। श्री गौरीशङ्कराय नमो नमः। गन्धपुष्पं समर्पयामि। ॐ नाभ्यासीदन्तरिक्षं श्रेष्ठो देवो सम्पददापद्भ्यां भूमिचासरोतासा लोकामुकल्पेनं। प्राणाय स्वाहा पानाय स्वाहा व्यानाय स्वाहा समानाय स्वाहा दानाय स्वाहा पूर्व स्वाहा श्री गौरी शंकराय नमः नैवेद्यं समर्पयामि। ओम हरि ओम मायाः पदतीर्याः सदा अमुपायाः च कुम्भणे बृहस्पति प्रसुतानन्तु मुक्तसंगता ऋतुफलं समर्पयामि। ऋतुफलां ते दक्षिणायां नक्षत्राणां यत्पुरुषाय च दक्षिणा अग्नि कर्माणां स्वदिशो मध्ये मध्ये कार्यं च उत्तराभूषणं वसुप्रसादं मुखं प्रसादं मातृं जलं समर्पयामि। ओम हरि ओम नमः करोमि। ओम हरि ओम महाविघ्नेश्वराय वरदाय सुरप्रियाय लंबोदराय सकलाय जगद्धिताय नागाननाय सुधियज्ञ विभूषिताय गौरीसुताय गणनाथ नमो नमस्ते। श्री गणपतये नमो नमः। ओम हरि ओम यात्रि स्वयं सुकृतना भवनस्य लक्ष्मी पापात्मता हृदयं हृदयस्य बुद्धिः सदा सतां गुरुजनस्य लज्जा तां स्वां हतायस्मन् परिपालयति विष्णुं भगवती मा पार्वती नमा कार्तिके स्कन्दाय नमः नन्दीश्वराय नमो नमः। ओम गौरीशंकराय नमो नमः। ओम हरि ओम महा। रत्ने कल्पितमासनं हिमजले स्नानं च दिव्याम्बरं नानारत्नविभूषितं निर्मला मूलाङ्गितं चन्दनं जाति चम्पकवेलपत्ररचितं पुष्पं च धूपं तथा दीपं देवदयानिधे पशुपते अत्कल्पितं गृह्णतां सौवर्णे नवरत्नखण्डरचिते पात्रे घृतं पायसं भक्ष्यं पञ्चविधं पयोदधियुतं रम्भाफलं पाननं शाकानामयुतं जलं रुचिकरं कर्पूरखण्डोजलं ताम्बूलं मनसा मया विरचितं भक्त्या प्रभो श्रीगुरु छत्रं चामरयोरयुगं व्यञ्जनकं चादर्शकं निर्मलं वीणावेर्मृदङ्गतालकला गीतं च नेद्यं तथा साष्टाङ्गां प्रणति स्थिरबहुविधा वैतसमस्तं मया संकल्पेन समर्पितं तव विभु पूजाग्राणं प्रभु। आत्मा स्वां गिरिजामति सहचरा प्राणशरीरं गृहं पूजा ते विषयोग भोगरचना निद्रा समाधिस्थिति संचारापदयो प्रदक्षिण विधि स्त्रोत्राणि सर्वा गिरो यदत् कर्म करोमि तदखिलं सम्भूतवाराननं सम्भूतवाराननं करतरकृतं वा गजं कर्मजं वा सर्वनयनजं वा मानसं वा परानं वेदममितं वा सर्वमेतत्समस्वा जय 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 करुणादे श्री महादेव शंभो जय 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 करुणादे श्री महादेव शंभो। गौरी शंकर भगवान की जय। ओम नमः पार्वती हर हर महादेव। हर हर महादेव शंभो हर हर महादेव शंभो। ओम हरि ओम चन्द्रमांशु जातो दक्षो सूर्यो अजायता श्रोत्रोद्वारस्य प्राणस्य मुखादग्निरजायताम्। ओम हरि ओम गजाननं भूतगणादिसेवितं कपीशजम्बोफलचारुवक्षणं मारुतं शोकविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम्। ओम हरि ओम जय शिव ओंकारा भोले जय शिव ओंकारा ब्रह्मा विष्णु सदा शिव भोले भोलेनाथ सदा शिव हरदांगीदार। ओम जय शिव ओंकारा एकानन चतुरानन पंचानन राजे भोले पंचानन। राजे हंसासन गरुड़ासन हंसासन गरुड़ासन वृषवाहन साजे। ओम जय शिव ओंकार। भुज चतुर्भुज दस भुज ते सोए बोले दस भुज ते सोए। तीनों रूप निरखता शंकर रूप निरखता त्रिभुवन जन मोहे। ओम जय शिव ओंकार। श्वेतांबर पीतांबर बाघांबर अंगे भोले बाघांबर अंगे। सनकादिक ब्रह्मादिक सनकादिक ब्रह्मादिक भूतादिक संगे। ओम जय शिव ओंकार। अक्षमाला वनमाला मुंडमाला धारी भोले मुंडमाला धारी। चंदन मृगमद सोए चंदन मृगमद सोए भोले शशिधारी। ओम जय शिव ओंकार। कर मध्ये जगमंडल चक्र त्रिशूल धरता भोले डमरू त्रिशूल धरता। सुख करता दुख हरता जग करता जग हरता जग पालन करता। ओम जय शिव ओंकार। काशी में विश्वनाथ विराजे नंदो ब्रह्मचारी भोले नंदो ब्रह्मचारी। जित उठ भोग लगाओ बाबा जी के दर्शन पाओ महिमा तिवारी। ओम जय शिव ओंकार। ब्रह्मा विष्णु सदाशिव जानत अविवेका भोले जानत अविवेका। प्रणक्षर के मध्य ओम अक्षर के मध्य तीनों एका। ओम जय शिव ओंकार। त्रिगुण शिव जी की आरती जो कोई नर गावे भोले प्रेम सहित गावे। कहत शिवानंद स्वामी मन भजत हरि हर स्वामी मन फल पावे। ओम जय शिव ओंकार। ओम जय शिव ओंकार भोले जय शिव ओंकार। ब्रह्मा विष्णु सदाशिव भोले भोलेनाथ सदाशिव हर नांगे धारा। ओम जय शिव ओंकार। ओम कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। त्वमेव माता च पिता त्वमेव त्वमेव बन्धो च सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देव देव। आवनं न जानामि न जानामि तव पूजां न जानामि। क्षम्यतां परमेश्वरा मन्त्रहेनं विदायिनं भक्तिनं सुरेन्द्रा। यद्पूजितं मया देवं परिपूर्णं तदस्तु मे। पापोऽहं पापकर्माणां पापात्मा पापसम्भवा। त्राहि मां पार्वतीनाथ सर्वपापेभ्यो। नानासुगन्धिपुष्पाणि यथा कालोद्भवानि च पुष्पाञ्जलि मया दत्तं घृणं परमेश्वरा। जगदीं जगमेकं देवितान् धर्मान् प्रथमान्यासान् तेनाकं महिमानं दशं पूर्वे साध्याः सन्देवाय सन्तान्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात्। कात्यायनी विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात्। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रो प्रचोदयात्। बोलो शंकर भगवान की जय। ओम नमः पार्वतीपतये। हर हर महादेव। ओम यानि कानि पापानि जन्मान्तरकृतानि तानि तानि नश्यन्तु प्रदक्षिणां पदे पदे। गौरी शंकर भगवान की जय।